यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी योनिनिवया कूटस्था कुलरूपिणी वीरगोष्ठी प्रिया वीरा नैष्कर्म्यानादरूपिणी विज्ञानकरणा कल्या विदग्धा वैद्यवासना तत्त्वाधिका तत्त्वमयी तत्त्वमर्थस्वरूपिणी सामगान प्रिया सौम्या सदा शिवकुटुम्बिनी सव्यापसव्यमध्यस्था सर्वा पत्नीवारिणी स्वस्था स्वभाव मधुरा धीरा धीर समर्चिता चैतन्याढ्य समाराध्या चैतन्य कुसुम प्रिया एकः शृगालः वनं गच्छति पिपासया बुभुक्षया वनं गच्छति सः वनं गच्छति वामतः पश्यति दक्षिणतः पश्यति अग्रतः पश्यति पृष्ठतः पश्यति स्वेदः जायते तृषा जायते तस्य स्वेदः जायते तृषा जायते किं च पश्यति सः किं च पश्यति पश्यति द्राक्षालता द्राक्षालता पश्यति द्राक्षालता